सर्वेभ्यः नमस्ते महोदय। नमो मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्य नघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। सर्वेषाम् अद्यतनकक्षायां स्वागतम् अस्ति। तत्र वयं गते पाठे यद्यत् पठितवन्तः एकवारं स्मृत्वा अग्रे गच्छामः। गते पाठे तावत् अस्माभिः सप्तशाक्यनामानि, शाक्यमुनिस्तु यः सशाक्यसिंहः सर्वार्थसिद्धः शौद्धोदनिश्चयः शौद्धोदनिश्च सः गौतमश्चार्कबन्धुश्च मायादेवीसुतश्च सः इति पठितम्। अद्य तावत् अस्माकं क्रमे पञ्चदशस्य पाठस्य आरम्भः भवति। प्रथमकाण्डस्य प्रथमवर्गस्य स्वर्गवर्गस्य तत्र 20 नामानि ब्रह्मणः पठनीयानि सन्ति। अतः ययोः द्वयोः पद्ययोः इमानि 20 नामानि उक्तानि वर्तन्ते, तत्पद्यद्वयम् अहम् एकवारं पठामि। ब्रह्मात्मभूः सुरज्येष्ठः परमेष्ठी पितामहः हिरण्यगर्भो लोकेशः स्वयंभूश्चतुराननः धाताब्जयो निर्द्रुहिणो विरिञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेधा विधाता विश्वसृड्विधिः इति अनयोः द्वयोः पद्ययोः ब्रह्मणः 20 नामानि उक्तानि वर्तन्ते। प्रथमं नाम ब्रह्मा, द्वितीयम् आत्मभूः, तृतीयं सुरज्येष्ठः, ततः परमेष्ठी, पितामहः, हिरण्यगर्भः, लोकेशः, स्वयंभूः, चतुराननः, धाता, अब्जयोनिः, द्रुहिणः, विरिञ्चिः, कमलासनः, स्रष्टा, प्रजापतिः, वेधाः, विधाता, विश्वसृड् विधिः। एतानि 20 ब्रह्मणः पर्यायनामानि सन्ति। वयमधुना एकैकं नाम आदाय किञ्चित् व्युत्पत्तिविचारं प्रतिशब्दं करिष्यामः। ब्रह्मा इत्यस्ति। किं कथयति? अत्र पश्यन्तु। बृंहति नाम वर्धयति। किं वर्धयति इति चेत् प्रजाः वर्धयति इति ब्रह्मा। सम्यक्। अत्र मूलतः कः धातुः? ब्रीहि वृद्धौ भौवादिकः धातुः भवति। ब्रीहि वृद्धौ अत्र किञ्चित् दर्शयामि। बृंहति
इत्यादीनि रूपाणि भवन्ति। बृहि, वृद्धौ। अत्र पश्यन्तु, बृंहति, बृंहतः, बृंहन्ति। हम्म? अस्य णिजन्तं रूपं तु एवं भवति, बृंहयति, बृंहयते। हम्म? परस्मैपदे आत्मनेपदे च। तर्हि अत्र बृंहति इत्यस्य कः अर्थः स्वीकृतः? वर्धयति। किमर्थं बृंहति एतस्य वर्धते इति रूपं न स्वीकृतम्? यतो हि वर्धयति इत्यत्र णिजन्तः प्रयोगः अस्ति। एषः वर्धयति कस्य णिजन्तः प्रयोगः अस्ति? वर्धते एतस्य। वर्धते, वर्धेते, वर्धन्ते एतस्य वर्धयति नाम वर्धनं कारयति। तर्हि अथवा अत्रापि वक्तव्यं बृंहयते अथवा बृंहयति। बृंहति इत्यपि णिजन्तपरतयैव वक्तव्यम् इति चेत् अत्र णिच् प्रत्ययः अस्ति। णिच्, णिचः अर्थः अस्ति, णिच् प्रत्ययः नास्ति, तथापि क्वचित् भवति। णिचः च कः अर्थः इति यदि भवतां स्पष्टता अस्ति तर्हि अत्रत्यः विचारः स्पष्टः भवितुमर्हति। हेतुमति च इति सूत्रमस्ति। प्रेरणार्थे णिच् भवति इति भवद्भिः सामान्यतया श्रुतं स्यादपि। यथा पठति, पाठयति। पठति सामान्यक्रिया, पाठयति प्रेरणाक्रिया। गच्छति, गमयति, ददाति, दापयति, एवं रीत्या। एवं तर्हि बृंहति एतस्य बृंहयति इति भवेत्, परन्तु तथा नास्ति। व्युत्पत्तौ बृंहति इति उक्तम्। नाम बृंह धातोः अत्र णिच् न विहितः चेदपि णिजर्थः अत्र अस्ति। एतादृशः णिजर्थः अन्तर्भावितण्यर्थः इत्युच्यते। एषः विषयः व्याकरणपठनवेलायां विस्तरेण चर्च्यते। बहुत्र प्रयोगाः तादृशाः भवन्ति वेदे, काव्ये, लोके, यत्र णिचं विनापि णिजर्थः भवति। उदाहरणाय पठति, अत्र णिच् नास्ति चेदपि णिजर्थः भवति क्वचित् प्रयोगानुरोधेन, सर्वत्र न, सर्वत्र न। अतः अत्रापि अन्तर्भावितण्यर्थः नाम धातोः अन्तः एव णिजर्थः भाव्यते अथवा भवति। एवमस्ति। तर्हि पश्यन्तु, उणादिसूत्रमेकमस्ति, बृंहेर्नो च इति मनिन्। धातोर्नस्य अदादेशः। समीचीनम्। एतत् किञ्चिदहं विलिख्य दर्शयामि। किम् एतत् सूत्रं किं करोति? बृंह धातुः यः अस्ति तस्य तस्मात् मनिन् इति प्रत्ययं करोति कर्तृर्थे, किञ्च धातोः नकारस्य अदादेशः एतत् कार्यद्वयं करोति। तर्हि पश्यन्तु, किञ्चित् दर्शयामि। आम्, एकक्षणम्, अत्र पश्यन्तु। बृंह धातुः इत्युक्तं खलु। वस्तुतः इतः अपि मूलस्वरूपं धातोः भवति बृंह। एतद् भवति धातोः स्वरूपं बृंह। पश्चात् अस्य नकारस्य नश्चापदान्तस्य झलि इत्यनेन सूत्रेण अनुस्वारः भवति, तदा एषः धातु बृंह इति रूपेण लभ्यते। नाम बृंह इत्यत्र यः अनुस्वारः दृश्यमानः अस्ति सः नकारस्य सकाशात् लभ्यते। अतः मूलतः एषः धातुः नोपधः अस्ति। नोपधो नाम नकारोपधः। उपधा नकारः अस्ति यस्य धातोः, तादृशः धातुः नकारोपधः। अतः बृंह इति धातोः
अधुनैव उणादिसूत्रं दर्शितं तेन मनिन् प्रत्ययः भवति। मनिन् एतस्य नकारस्य इति संज्ञा भवति, इकारः उच्चारणार्थं मन् अवशिष्यते। अपि च तेनैव उणादिसूत्रेण बृंह इति धातौ यः नकारः अस्ति तस्य नकारस्य स्थाने अकारादेशः अपि क्रियते इत्यपि एतत् सूत्रं कथयति। तर्हि पश्यन्तु, बृन् इत्यत्र यः नकारः अस्ति तस्य स्थाने अकारः कृतश्चेत् का स्थितिः भविष्यति? अ ह मन्। नाम बृह् इति आसीत् खलु, नकारस्य स्थाने एषः कृतः, अन्यत् तु तथैव तिष्ठति। समीचीनम्। तदनन्तरम् इको यणचि इत्यनेन बकारोत्तरवर्ती यः ऋ वर्णः अस्ति तस्य ऋकारस्य स्थाने रेफादेशः क्रियते। सम्यक्। ब ऋ ह मन् एतद्मेलनेन ब्रह्मन् इति रूपं सिद्धं भवति। ततः विभक्तिकार्यं यदा कुर्मः सुप्रत्ययः आगच्छति। राजन् एतस्य राजा इति यथा सिद्ध्यति तद्वत् ब्रह्मन् एतस्य ब्रह्मा इति सिद्ध्यति। राजा राजानौ राजानः, ब्रह्मा ब्रह्माणौ ब्रह्माणः, एवं रूपाणि भवन्ति, राजन् शब्दवत् रूपाणि भवन्ति। समीचीनं। तर्हि कोऽर्थः अवगतः? नाम प्रजाः वर्धय, प्रजानां वर्धनं कारयति। सृष्टेः उत्पादकः अस्ति खलु, तस्मात् अन्याः प्रजाः जायन्ते, ततः तासु प्रजासु अपि वृद्धिः भवति, वृद्धेः वृद्धिं कारयति सः इति भावः। महोदय, तत्र अकारः पूर्वरूपं वा? नैव। एकवारं दर्शयतु पुनः। आमाम्, अत्र पश्यतु, बृ पूर्वरूपं न। बृ अ इति अस्ति। हा, अत्र अत्र हा ब्र एतदनन्तरं मया अ अपि लेखनीयम्। बृ अ इति अवस्थायाम् इको यणचि इत्यनेन अस्य ऋ वर्णस्य स्थाने रेफः जातः, तावदेव। अस्तु। एवं खलु। आम् आम्। ब्रह्मन् इति धातृ अंश धात्रंश इत्यादिषु यथा तथा। आम्। बृंहति वर्धते वा, अणिजन्तपरतयापि अर्थः स्वीकृतः अस्ति। पूर्वं तु अन्तर्भावितण्यर्थः इत्युक्त्वा णिजर्थः स्वीकृतः। अधुना तावत् अन्यन्तर्थे अपि स्वीकृतं, नाम बृंहति अर्थात् वर्धते, तस्य सर्वदा सर्वत्र वृद्धिरेव भवति। कस्य? ब्रह्मणः। यथा एकवारं वृद्धिम् आरब्धवान् सः, सृष्टेः उत्पत्तिम् आरब्धवान्, ततः परम् उत्तरोत्तरम् अस्माकं वृद्धिः नाम ब्रह्मणः वृद्धिरेव। अस्माकं वृद्धिः जायमाना अस्ति अग्रे इति चेत् ब्रह्मणः एव वृद्धिः जायमाना अस्ति, यतः वयं सर्वेपि तस्य सकाशात् उत्पन्नाः। अतः एषा अपि व्युत्पत्तिः तत्र स्वीक्रियते इति। ब्रह्मन् मूलतः शब्दः भवति ब्रह्म नामसु पुल्लिङ्गे, पुल्लिङ्गेषु, नाम अत्र साहचर्यात् पुल्लिङ्गत्वम् अस्ति, ब्रह्मन् इति शब्दः सिद्धः भवति। ब्रह्मन् शब्दः नपुंसकलिङ्गे अपि अस्ति, परन्तु तत्र अर्थः भवति विभुः सर्वव्यापकः परमात्मा। ब्रह्म तस्य विभोः सकाशात् उत्पन्नः, ततः च प्रजाः अग्रे प्रवृत्ताः। तादृशे अर्थे पुल्लिङ्गता स्वीक्रियते। परमात्मार्थे तत्र नपुंसकलिङ्गे ब्रह्म ब्रह्मणि ब्रह्माणि एवं रीत्या स्वीक्रियते इति। अग्रिमः शब्दः अस्ति आत्मभूः इति। आत्मभूः इति विषये किं कथयति? पश्यन्तु। आत्मनः अर्थात् विष्णोः सकाशात्,
भवति इत्यत्र अन्वयः अस्ति। अत्र पश्य, भवति आत्मनः, आत्मा कः? विष्णुः। विष्णुः एतस्य कः अर्थः? आत्मा। आत्मा कः? विष्णुः। विष्णु इत्यत्रापि अग्रे निर्वचनम् आगमिष्यति, तदा वयं द्रक्ष्यामः। विष्णुव्याप्तौ इति धातोः नुक् प्रत्ययं कृत्वा विष्णुशब्दः सिद्धः भवति। नाम सर्वत्र व्याप्तिः यस्य भवति, यस्याः चेतनायाः, सा चेतना आत्मा अथवा विष्णुः इत्युच्यते। अतः आत्मनः सकाशात् भवति, अथवा एवमपि विग्रहः भवति, आत्मना अर्थात् स्वयमेव भवति, तादृशः आत्मभूः इति। हा, आत्मनः सकाशात् भवति, अपि च आत्मना भवति नाम स्वयमेव भवति। वचनविरोधः इव भासते खलु यदि बहिर्भागात् पश्यामः? तथा नास्ति। नाम वचनविरोधः कुतः? नाम एकत्र तु वदन्ति विष्णोः सकाशात् भवति, अपरत्र भवन्तः वदन्तः सन्ति आत्मना अर्थात् स्वयमेव भवति सः ब्रह्मा। कथमेव एका व्युत्पत्तिः वक्तव्या, वचनविरोध इव जायते खलु। इति चेत् वचनविरोधः नास्ति, अत्र सैद्धान्तिकपक्षः कश्चन चर्चनीयः भवति समन्वयनाय। आत्म नाम आत्मनः सकाशात् नाम विष्णोः सकाशात् ब्रह्मा उत्पन्नः। नाम इदानीं वर्तमाने अस्माकं पुरतः मैथुनी सृष्टिः वर्तते। सम्यक्। परन्तु अस्तु, अहं मम पितुः सकाशात् जन्म प्राप्तवान्, मम पिता पितामहात्, पितामहः तस्य पितुः सकाशात्, अग्रे अग्रे गच्छामः, सृष्टेः क्रमं पश्यामः चेत् अस्तु। ऋषयः ऋषयः कुतः? ब्रह्मणः सकाशात्। ब्रह्मः कुतः? हा? तर्हि ब्रह्मा अपि किं मैथुन्या सृष्ट्या उत्पन्नः वा? न। क्वचित् तु ईश्वरेण सृष्टेः आरम्भः करणीयः एव आसीत् खलु। तदर्थं तत्र मैथुनीं सृष्टिं विना कश्चन निर्मातव्यः आसीदेव। अन्यथा अन्ततः प्रश्नः स एव भवति अस्माकं पुरतः। तर्हि तस्य पितरौ कः? तस्य पितरौ कः? तस्य तस्य पितरौ यौ स्तः, तयोः पितरौ कः? गौ, तयोः पितरौ कौ? एवं रीत्या अग्रे अग्रे प्रश्नः भवति इति चेत् तर्हि एतादृशजिज्ञासानां समाधानाय वैदिकं वाङ्मयमेव प्रमाणं भवति। वैदिके वाङ्मयेपि चर्चितः सृष्टिक्रमः प्रमाणं भवति। अथवा वयं तादृशाः योगिनः स्याम यत् योगबलेन समाधौ स्थित्वा एतं सर्वमपि सृष्टिक्रमं द्रष्टुं शक्नुयाम। यदि तावत् सामर्थ्यं तर्हि उत्तमं, यदि तावत् सामर्थ्यं न तर्हि शास्त्रं प्रमाणं भवति। एवमस्ति। इति तु नाम विष्णोः सकाशात् कश्चन जनः आदौ निर्मितः, केऽपि जनाः प्रकटिताः निर्मिताः, ततः अग्रे सृष्टिः आरब्धा। अतः विष्णोः सकाशात् ब्रह्मा जातः इति एकः अस्याः व्युत्पत्तेः समन्वयनं भवति। पुनः आत्मना स्वयमेव वा भवति इत्यपि उक्तं खलु। स्वयमेव भवति नाम तदेव यत् तस्य निर्माणार्थं कस्य कयोश्चित् द्वयोः शरीरस्य अथवा स्थूलभूतस्य कस्यचित् जनस्य अपेक्षा नास्ति इति अत्र भावः अस्ति। वस्तुतः ईश्वरस्य एव प्रतिरूपभूतः सः, तस्मिन् चेतना अस्ति। एका सृष्टिक्रम सृष्टिचक्रचालनाय तस्मै एकं स्थूलं रूपं दत्तं परमात्मा। नाम वस्तुतः सः स्वयमेव जातः वर्तते। यथा वयम् अस्मदादयः यथा कयोश्चित् पित्रोः आलम्बनं स्वीकृत्य उत्पन्नाः भवामः, तथा ब्रह्मा न जातः अस्ति इति अत्र अभिप्रायः। अस्तु, अत्र आत्मन् इति उपपदे सति भूधातोः भुवः संज्ञान्तरयोः इति सूत्रेण क्विप् इति प्रत्ययः भवति। आत्मन् भू क्विप्
क्विपः सर्वलोपः भवति। नाम सर्वात्मना लुप्यते एषः क्विप्। आत्मन् भू, ततः आत्मन् इत्यत्र नकारस्य इति संज्ञा भवति। आत्मभू आत्मभू, अ, तत्र आत्मभूः आत्मभुवौ आत्मभुवः एवं रीत्या रूपाणि भवन्ति। प्रथमा विभक्तेः एकवचने तु आत्मभूः, आत्मभू शब्दात् सुप्रत्ययो भवति, तस्य रुत्वं विसर्गादिकं च कृत्वा आत्मभूः इति रूपं सिद्धं भवति। अपि च वस्तुतः अत्र आत्मन् शब्दः अग्रे आगमिष्यति, तत्रैव वयं विस्तरेण तद्विषये चर्चिष्यामः। अत्र अतसातत्यगमने इति धातोः मनिण् प्रत्ययं कृत्वा आत्मन् इति शब्दः अपि सिद्धः भवति। सामान्यतया तद्विषये उक्तम्, अग्रे आगमिष्यति आत्मन् शब्दः, तदा विस्तरेण चर्चिष्यामः। अग्रिमं नाम पश्यामः, सुरज्येष्ठः इति। हम्म? तत्र किं कथयति? आम्, सुरेषु ज्येष्ठः। सुरशब्दः अस्माकं देवनामसु आगतः आसीत् खलु। हम्म? सुष्ठुराति अर्थात् ददाति अस्माकम् अभीष्टं, सः सुरः भवति। अथ सुरधातोः कप् प्रत्ययं कृत्वा अपि सुरशब्दः सिद्धः भवति। तेषु एषः ज्येष्ठः भवति, नाम देवता एव अयमपि, परन्तु सुरेषु सुरेषु अग्रगण्यः, तेषां ज्येष्ठः भवति एषः। हा? अ, देवेषु नाम ज्येष्ठ इति शब्दस्यापि वयं व्युत्पत्तिम् अग्रे पठिष्यामः। तत्र प्रशस्यः वृद्धः इत्यर्थे प्रशस्य इति शब्दात् इष्ठन् प्रत्ययः भवति। पुनः प्रशस्य इति स्थाने ज्य इति आदेशः भवति। प्रशस्यस्य शः इत्यादीनि तत्र सूत्राणि वर्तन्ते, तत्र ज्येष्ठशब्दः अपि व्युत्पाद्यते, आगमिष्यति अग्रे, तदपि द्रक्ष्यामः। सद्यः तु नाम इष्ठन् प्रत्ययान्तः एषः भवति। प्रशस्य शब्दस्य स्थाने ज्य इति आदेशः भवति। इष्ठन् एतस्य इष्ठ इति अवशिष्यते। ज्य इष्ठ मेलनेन ज्येष्ठ इति उदाहरणं सिद्धं भवति। सूत्रं भवति ज्यच इति अहं स्मरन् अस्मि, क्षणमेकं दर्शयामि। प्रशस्यस्य च ज्यच, सत्यम्, अत्र पश्यन्तु। प्रशस्यस्य शः ज्यच, पश्यन्तु, प्रशस्य शब्दस्य ज्य इत्ययम् आदेशः भवति, अजाद्यः प्रत्ययो भवति परतः। अयम् येषाम् अतिशयेन प्रशस्यः ज्येष्ठः इति। अतिशयेन प्रशस्तः भवति ज्येष्ठः, अतः एवं रीत्या तत्र व्युत्पत्तिविचारं कुर्मः। समीचीनं। सुरज्येष्ठः। अग्रे अस्ति परमेष्ठी, परमेष्ठी, परमेष्ठिनौ, परमेष्ठिनः, परमेष्ठिन् इति अत्र मूलतः शब्दः भवति। कथं सिद्ध्यति पश्यामः। पश्यन्तु, परमे व्योमनि, हम्म, नाम परमं व्योम यत् वर्तते, व्योम नाम आकाशं, व्योमन् शब्दः भवति, व्योम व्योम्नि, व्योम व्योमनि, कर्म कर्मणि कर्माणि इति वत् व्योम व्योम्नि व्योमानि एवं रूपाणि भवन्ति। तर्हि परमम् आकाशं यद् वर्तते तस्मिन् चिदाकाशे, चिद् भवति ज्ञानं, ज्ञानरूपी यद् आकाशं वर्तते तस्मिन् ब्रह्मपदे वा तिष्ठति। नाम अ, तत्र परमशब्देन एते एते अर्थाः स्वीकृताः वर्तन्ते। परमशब्देन अत्र नाम तत् परमं व्योमपि भवितुम् अर्हति, चिदाकाशमपि भवितुम् अर्हति, ब्रह्मपदमपि भवितुम् अर्हति। एते सर्वेपि परमशब्देन अत्र उक्ताः वर्तन्ते। तत्र तादृशे परमे एषः तिष्ठति। तर्हि परमे इति सप्तम्यन्ते उपपदे स्था धातोः
इनि प्रत्ययः भवति, उणादिसूत्रं भवति। पश्यन्तु, परमे स्थः कित् इति। कोऽर्थः अस्य? परमे इति उपपदे सति स्था धातोः इनि प्रत्ययः भवति, स च कित् भवति इति अस्य उणादिसूत्रस्य अर्थः अस्ति। इनि एतस्य इन् अवशिष्यते, कर्तृर्थे एषः प्रत्ययः भवति। का स्थितिः जायते? परम ङि, नाम परमे इति सप्तम्यन्तमस्ति खलु, अतः विग्रहे ङि इति प्रत्ययः भवति। परम ङि स्था इन्, अर्थात् इनि इति इत्यत्र इकारः उच्चारणार्थः, तस्य इन् अवशिष्यते। परम इन्, परम ङि स्था इन्। समीचीनम्। ततः आतोलोप इति च इत्यनेन धातोः स्था इति आकारस्य लोपः भवति। परम इ स्थ इन्, परम इ स्थिन् इति जायते। ततः तत्पुरुषे कृतिबहुलम् इत्यनेन सप्तम्याः अलुक् भवति। नाम परम ङि इत्यत्र यः ङि इति प्रत्ययः अस्ति खलु, तस्य सुपोधातुप्रातिपदिकयोः इत्यनेन सूत्रेण लुक् प्राप्तः भवति। परन्तु तत्र तत्पुरुषे कृतिबहुलम् इत्यनेन अलुक् भवति, अतः अलुक् समासः अपि अत्र अस्ति। अतः ङि इति न लुप्यते। अतः परम इ आदुगुणः इत्यनेन गुणः भवति, परमे स्थिन् इति जातम्। परमे स्थिन् इति यदा भवति तदा एकं वार्तिकम् अस्ति षत्वप्रकरणे, स्था स्थिन् स्थृण। अनेन वार्तिकेन स्थिन् इत्यत्र विद्यमानस्य सकारस्य षत्वं भवति। परमे षथिन्, स्थिन् इत्यत्र यः स अस्ति तस्य मूर्धन्य षकारः भवति। परमे षथिन् अथवा परमे ष्ठिन्। परमे ष्ठिन् इत्यवस्थायां ष्टुना ष्टुः अनेन सूत्रेण थकारस्य ठकारः भवति। परमे ष्ठिन्, ततः सुप्रत्ययो भवति। परमेष्ठिन्सु, सौ च इत्यनेन उपधा दीर्घः भवति, अर्थात् ईकारस्य दीर्घः भवति। परमेष्ठीन्सु, कन्याभिः दीर्घासु विस्मृतं हल् इत्यनेन सोर्लोपः भवति। परमेष्ठीन् न लोपः, प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। परमेष्ठी एवं रूपाणि भवन्ति। परमेष्ठी, परमेष्ठिनौ, परमेष्ठिनः एवं रीत्या रूपाणि अत्र भवन्ति। समीचीनम् इति एवम् अर्थः ज्ञातव्यः। एतदर्थं ब्रह्माणं परमेष्ठिनम् इति वदन्ति, अथवा परमेष्ठी सः इति वदन्ति। पितामहः इत्यपि तस्य नाम अस्ति। तर्हि कथम् अस्य शब्दस्य निर्वचनं करोति व्याख्याता? पश्यन्तु। लोकपितॄणां, नाम लोके ये पितरः आद्येषु पितृषु प्रसिद्धाः जाताः, मरीच्यादीनाम् अर्यमणादीनां वा पिता, अतः पितामहः इति सः उच्यते। नाम तत्र गोत्रपरम्परा भवति खलु, तत्र ऋषिपरम्परा भवति, ऋषयः भवन्ति। विष्णोः सकाशात् ब्रह्मा, ब्रह्मणः सकाशात् तत्र मरीच्यादयः ऋषयः, अर्यमादयः च उत्पन्नाः, ततः अग्रिमः लोकः। अतः अस्य लोकस्य पितामहः भवति सः। अस्मादृशः यः लोकः अस्ति सः साक्षात् ब्रह्मणः न उत्पन्नः। ब्रह्मणा ये अग्रे कृताः ऋषयः तेभ्यः वयम् उत्पन्नाः। अतः एव अस्माकं सा परम्परा भवति, गोत्रपरम्परा। एते भारद्वाजीयाः, एते कौण्डिन्यगोत्रीयाः, एते अत्रि आत्रेयादयः, वसिष्ठादयः, मरीच्यादयः। अतः सः पितामहः उच्यते। तत्र पितामह शब्दः पाणिनीयवाङ्मये एकेन सूत्रेण निपात्यते। तत् सूत्रमत्र कथयति, पश्यन्, किञ्चिदिव कथयति, समग्रं सूत्रमेवं भवति। पितृव्यमातुलमातामह पितामहाः, एवं रीत्या तद्धितेषु एतत् सूत्रं पठ्यते। इति साधुः, नाम अने अने अस्मिन् सूत्रे निपातनेन एव एषः शब्दः साधुत्वं भजते। वस्तुतः अत्रापि यदा वयं
नाम पितामहशब्दे किं किं निपातितम् इति पश्यामः यदि, तर्हि अष्टाध्याय्याम् इतोपि अत्र अवान्तरवार्तिकानि कृतानि सन्ति। अ, पितृडामहच् इति प्रत्ययः कृतः अस्ति इति स्मरन् अस्मि, एकवारं पश्यामि। पितृव्य अहं दर्शयामि, पश्यन्तु। पितृव्य, हा, अत्र पश्य, पितृव्य मातुल, मातुल मातामह पितामह, मातृपितृभ्यां पितृडामहच्, सत्यं, डामहच् प्रत्ययः कृतः भवति। नाम पितृ इति शब्दात् डामहच् प्रत्ययं कृत्वा अत्र पितामह शब्दः सूत्रे निपातितः अस्ति इति भावः। तर्हि कथं स्थितिः भवति? पितृशब्दः डामहच् प्रत्ययः, नाम पितुः अपि पितुः अर्थे एषः डामहच् इति प्रत्ययः निपातितः भवति। तर्हि अत्र पितृ इति शब्दात् यः विहितः डामहच् प्रत्ययः, तस्य प्रत्ययस्य आमः इति अवशिष्यते। डकारस्य इति संज्ञा भवति, चकारस्य इति संज्ञा भवति, आमः इति जायते। तर्हि पितृ आमः इत्यवस्थायां पितृ इत्यत्र यः ऋवर्णः अस्ति तस्य लोपः भवति टेः अनेन सूत्रेण। ऋवर्णस्य किम् अवशिष्यते? पित् आमः, मेलयामः चेत् पितामह, एवं रूपं सिद्धं भवति। एवं पितृशब्दः अपि सिद्धः भवति। पितृशब्दः साधनीयश्चेत् तदपि अग्रे आगमिष्यति, तर्हि तस्यापि निर्वचनम् अग्रे वयं श्रोष्यामः। पाति इति पिता, पाति अर्थात् रक्षति। तर्हि तत्र पाधातोः त्रिच् प्रत्ययः भवति, अपि च नप्तृनेष्टृतोष्टृहोतृपोतृभ्रातृजामातृमातृपितृदुहितृ इत्यादि उणादिसूत्रे निपातनकारणादेव धातोः आकारस्य इकारादेशः च भवति। पितृ इति शब्दः सिद्धः भवति। अस्तु, तर्हि एवं पितामह शब्दस्य, नाम ब्रह्मणः अर्थे पितामह शब्दः कथं प्रयुक्तः तद्विषये अस्माभिः अत्र विचारितं। लोके अपि पितामहाः भवन्ति, नाम अस्माकं पितुः अपि यः पिता अस्ति सः पितामहः भवति। प्रकृते ब्रह्मा कथम् अस्माकं पितॄणां पिता भवति, तादृशीं व्युत्पत्तिं पुरस्कृत्य सः पितामहः, नाम ब्रह्मणः एकं नाम पितामहः इति भवति इति उच्यते। समीचीनम्, एवमस्ति। अग्रे हिरण्यगर्भः इति तस्य नाम कथम् अस्ति तदपि पश्यामः। पश्यन्तु, हिरण्यं, हिरण्मयम् अण्डम्, तस्य गर्भः इव इति उच्यते। तस्य गर्भः इव अस्ति एषः, अतः सः हिरण्यगर्भः इति उच्यते। कः? ब्रह्मा। तत्र हिरण्यशब्दस्य बहवः अर्थाः भवन्ति, यथा सुवर्णं, धान्यं, शाकं, वस्त्रं, चन्द्रं, लौहं, काञ्चनम्, अमृतम्, एतादृश बहवः अर्थाः सन्ति। परन्तु अत्र कथं सङ्गतिः करणीया तद्द्रष्टव्यम्। रेतः नाम वीर्यम् इत्यपि अर्थः भवति, द्रव्यम् इत्यपि अर्थः भवति। तत्र हर्य गतिकान्त्योः इति धातोः हर्यते, कन्यन, हिरच इति उणादिसूत्रेण हिरण्यशब्दः सिद्धः भवति। यदा आगमिष्यति अग्रे तदा वयं विस्तरेण द्रक्ष्यामः। अधुना तावत् हिरण्यगर्भः इति समासात् कथं युक्त्यर्थः निर्गतः भवति तत् पश्यामः। किमुक्तं? हिरण्यं, हिरण्मयम् अण्डम्, हिरण्यम् अर्थात् हिरण्मयम् अण्डं नाम एकः अण्डविशेषः, तस्य गर्भः इव। अथवा हिरण्यं
गर्भे अस्य एवमपि विग्रहः कृतः दृश्यते। एतस्य ज्ञानाय मनुः यदा सृष्टिक्रमं कथयति मनुस्मृतौ, तत्र आदौ एव आरम्भे एव कश्चन श्लोकः आगच्छति। तस्य श्लोकस्य अंशः दत्तः अस्ति, अत्र पश्यन्तु। तदण्डमभवत् हैमं, तदण्डम् अभवत् हैमं, तदण्डमभवत् हैमं सहस्रांशु समप्रभम् इति मनोक्तेः। नाम अत्र ब्रह्मणः उत्पत्तिविषये उक्तं वर्तते। तत् किञ्चित् अहं दर्शयामि भवतां कृते। अत्र पश्यन्तु, एते सन्ति। नाम एषा मनुस्मृतिः अस्ति आरम्भात्, तत्र प्रथमाध्यायः। एतान् श्लोकान् यदि वयं पठामः, अर्थपुरस्सरमत्र चिन्तनं कुर्मः, इतोपि स्पष्टता भवतां भविष्यति। सम्यक्, अत्र अस्ति, पश्यन्तु। नवमः श्लोकः प्रथमाध्यायस्य। तदण्डम् अभवद्धैमं सहस्रांशु समप्रभम्। तस्मिन् यज्ञे स्वयं ब्रह्मा सर्वलोकपितामहः। इतः प्राक्तनश्लोकान् यदि पठामः तदा इतोपि स्पष्टता भवति। सम्यक्। वह बीज ईश्वर इच्छा से सूर्य के समान चमकीला सुवर्ण का सा गोला हो गया। उसमें संपूर्ण विश्व के पितामह स्वयं ब्रह्मा का प्रादुर्भाव हुआ। अर्थात तदेव, नाम तस्य ईश्वरस्य अ, एकस्य विशिष्टस्य तेजसः सकाशात् एव, अण्डशब्देन अत्र तदेव ईश्वरस्य एकं विलक्षणं तेजः, तस्य सकाशात् एव एषः उत्पन्नः वर्तते। कः? पितामहः ब्रह्मा इति मनुस्मृतौ ब्रह्मणः कृते पितामहः इति उक्तं वर्तते। अतः एवं रीत्या वाङ्मयात् एव सङ्कलनं कृत्वा अमरकोशकारेण पर्यायशब्दाः एकत्र लिखिताः, तावदेव। समीचीनम्। अतः अतः कारणादेव हिरण्यस्वरूपः तेजस्वरूपः यः परमात्मा, हम्म, अ, तत्र हिरण्यं, तत् अण्डं तस्य गर्भ इव, नाम तस्य अन्तः गर्भे एषः ब्रह्मा जातः, ततः तस्मात् गर्भात् निर्गतः। एतादृशीं व्युत्पत्तिं पुरस्कृत्य अत्र तस्य हिरण्यगर्भः इति एकं नाम उच्यते। वस्तुतः अन्ततः भावार्थः एषः एव अस्ति यत् परम तेजस्स्वरूपात् ब्रह्मणः एव परमतेजस्स्वरूपात् सर्वव्यापकात् विभोः परमेश्वरस्य सकाशादेव ब्रह्मा जातः इत्येव अभिप्रायः अन्ततः अत्रापि अवगन्तव्यः। अग्रे पश्यन्तु, सः लोकेशः अस्ति। लोकेशविषये लोकानाम् ईशः लोकेशः, तावदेव। तत्र लोक् इति धातोः अच् प्रत्ययं कृत्वा लोकशब्दः सिद्धः भवति। ईश ऐश्वर्य इति धातोः अपि अच् प्रत्ययं कृत्वा ईशशब्दः सिद्धः भवति। अतएव अत्र उक्तं, पश्यन्तु, लोकानाम् ईशः किमपि नास्ति, षष्ठी तत्पुरुषसमासः अत्र अस्ति। सम्यक्। नाम लोकानां सः स्वामी भवति। किमर्थं? यतोहि उत्पत्तिः तस्मात् जाता अस्ति खलु। अतः अग्रे पश्य, स्वयंभूः इत्यस्ति। स्वयमेव भवति एवं विग्रहः क्रियते। कथं स्वयमेव भवति इति कश्चन विचारः अस्माभिः पूर्वं कृतः। स्वयमेव भवति इति स्वयमिति उपपदे सति भुवः इति क्विप्, एतत् समग्रं सूत्रं भवति भुवः प्रभवः। सम्यक्। तेन क्विप् प्रत्ययः भवति। अतः तत्र स्वयमिति अव्ययं भवति मान्यः। तत्र स्वयमात्मना इति अग्रे कथयिष्यति, तृतीये काण्डे अव्ययवर्गे कथयिष्यति स्वयम् इति विषये, वयं तत्र पठिष्यामः। तत्र सुष्ठु अयते इति अर्थे सु इति उपसर्गपूर्वकात् अय धातोः
अम् इति प्रत्ययं कृत्वा स्वयम् इति शब्दः सिद्धः भवति। एतत् सर्वम् अग्रे वयं पठिष्यामः। तर्हि स्वयम् इति उपपदे भूधातुः क्विप् भवति, कुत् सर्वलोपी भवति। यथा आत्मभूः इति साधितं तद्वत् स्वयं भूः इति साधितं। नाम अस्य उत्पत्त्यर्थं वस्तुतः ईश्वरस्य परम परम सर्वव्यापक विभोः ईश्वरात् अतिरिक्तस्य अन्यस्य कस्यापि अपेक्षा न भवति। यथा अस्मदादीनां कृते द्वयोः पित्रोः अपेक्षा भवति, तद्वत् ब्रह्मणः अपेक्षा न भवति उत्पत्त्यर्थम्, अतः सः स्वयंभूः वर्तते। समीचीनम्। हा, अग्रे चतुराननः। चत्वारि आननानि, पश्यन्तु अत्र लिखितं खलु, चत्वारि आननानि यस्य, बहुव्रीहि समासः अत्र वर्तते। अत्र वस्तुतः एकः शब्दः भवति चतुर् इति शब्दः। सम्यक्, तस्य मूलतः नाम मूलशब्दः चतुर् इत्येव भवति। सम्यक्। नित्यबहुवचनान्तः त्रिषु लिङ्गेषु च भवति। चत्वारः, चतस्रः, चत्वारि, एवं रूपाणि भवन्ति। आननानि, आननं नाम मुखं भवति। तत्र वयम् आङ् उपसर्गपूर्वक अनधातोः ल्युडन्तं रूपम् आननं पठिष्यामः अग्रे। अतः तानि चत्वारि आननानि कानि? ऋग्यजुस्सामाथर्वरूपाणि। तस्य चत्वारि मुखानि वेदरूपाणि भवन्ति, अतः सः चतुराननः इति उच्यते। समीचीनम्। अग्रे किमस्ति? हा, अग्रे इतोपि धाताब्जयो निर्द्रुहिणो विरञ्चिः कमलासनः स्रष्टा प्रजापतिर्वेदः विधाता विश्वसृड्विधिः। एतेषां रूपाणां विषये वयम् अग्रिमे पाठे पठिष्यामः मान्यः। अद्य तावत् एकस्य श्लोकस्य अस्माभिः यद् निर्वचनं श्रुतं तद्विषये अथवा गते पाठे वा भवतां क्वापि शङ्का अस्ति तर्हि पृच्छन्तु, अन्यथा वयं मङ्गलमुखेन उपसंहरणं कुर्मः। महोदय नमस्ते। आं महोदय, वदतु। महोदय सकाशात् इति अव्ययम् अस्ति। सकाशात् इति यद्यपि सकाश व्युत्पत्ति सकाश इति शब्दस्य पञ्चम्यन्तम् अस्ति, अव्ययत्वेन तु द्रष्टव्यं, प्रायः न स्यात्। सकाशः इत्यस्य अर्थः भवति निकटे, समीपे, समीपः। अस्तु अस्तु महोदय। तस्य पञ्चम्यन्तं अकारान्त प्रातिपदिकं तस्य प्रथमा एकवचने सकाशात्, पञ्चमी एकवचने। पञ्चमी एकवचनं सकाशात्। आं महोदय, आम्। अस्तु महोदय, गतवर्गे यत् पूर्वं सूत्रमस्ति महोदय, तस्य कृते महोदय अन्तिमं पङ्क्ते अत्र अत्रापि महोदय अत्रापि अत्र महोदय अत्र अन्तिमं महोदय यत् लिखितं, तथापि देवविरोधित्वेन बुद्धि उपारोहात्। अस्तु अस्तु अस्तु। अत्र महोदय उपारोहो इत्यस्य को अर्थः? नाम तत्र पश्यन्तु, किं यद्यपि वेदविरुद्धार्थानुष्ठातृत्वात् जिनशाक्यो नरकवर्गे वक्तुम् उचितो, नाम नरकवर्गे एव एतेषां पाठः करणीयः, तथापि देवविरोधित्वेन बुद्धौ उपारोहात् अत्रैव सत्यं। पश्यन्तु, उपारोहविषयः नाम एकप्रकारेण आरोहः एव भवति, जिसको हम हिंदी में बोलते हैं चढ़ना। ठीक है, अत्र समन्वयनं कृत्वा वदामि। अस्माकं बुद्धौ यदा कश्चन अनुलोमविषयः उपस्थितः भवति, तदा बुद्धौ तस्य विलोमविषयस्यापि उपस्थितिः जायते। सर्वदा एव न भवति, कदाचित् भवति। उदाहरणाय
मया गृहे गौः पालनीयः, गोः रक्षा करणीया। तर्हि गोः रक्षा समये मम बुद्धौ कदाचित् गोः विनाशः अपि बुद्धौ आरूढः भवति। न अहं विनाशं करोमि इति न, अरे लोके तादृशाः अपि जनाः सन्ति ये दुष्टाः गां खादन्ति, गोः हिंसां कुर्वन्ति, अतः गौः रक्षणीयः। अतः यत्र मयि देवत्वम् अस्ति अथवा कञ्चन अन्यं जनम् अहं पश्यामि, एषः गोः रक्षणं कुर्वन् अस्ति, ओह कियान् उत्तमः जनः अस्ति, गां पालयति। परन्तु पक्षे एव कदाचित् बुद्धौ एतस्य विषयस्यापि उपारोहः जायते। सरलभाषया कथयामि चेत् तस्य विषयस्य उपस्थितिः जायते। आम्, केचन जनाः गोः नाशम् अपि कुर्वन्ति, विनाशम् अपि कुर्वन्ति। कदाचित् सः विषयः तत्र उपस्थितः बुद्धौ आरूढः भवेदेव इति नास्ति, कदाचित् भवत्यपि। एवमेव प्रकृते अपि देवानां चर्चा जायमाना अस्ति खलु। अतः देवानां चर्चा यदा क्रियमाणा अस्ति तदा तेषां कश्चन विपरीतपक्षः अपि बुद्धौ आरूढः भवति। देवाः चेत् दैत्याः अपि भवन्ति, तेषां विरोधिनः। अतः एवं बुद्धौ दैत्यानाम् अपि उपस्थितिकारणात् ते अत्र एव उक्ताः इति समन्वयनं कृतवान् अस्ति एषः व्याख्यात्। अतः उपारोह शब्दात् एवमत्र बुद्धेः उपारोह शब्दात्, बुद्धेः उपारोह प्रसंगात् एवमत्र सरलतया समन्वयनम् अथवा व्याख्यानं करणीयं महोदय। अस्तु महोदय, धन्यवादः। हाँ। जी वंशी महोदय। नमस्कारः महोदय। तत्र एकः संशयः, तत्र सुरेशः इति अस्ति किल, तत्र शब्दः तृतीयशब्दः न्यूनः श्रूयते, भवत्या वाल्यूम् अधिकं करोति वा? अधुना श्रूयते वा महोदय? अधुना श्रूयते। अस्तु, नमस्कारः महोदय। सुरज्येष्ठः इति अस्ति किल, तत्र आम्। समासः कथं भवति? तत्र न निर्धारणे इत्यनेन सुरेषु ज्येष्ठः नृणां ज्येष्ठः इति समासः न भवति किल। नृणां ज्येष्ठः, द्विजः श्रेष्ठः। तत्र यदि श्रेष्ठः गुणजातिक्रियासु यदि तत्र निर्धारणं भवति, तत्र समासः न भवति किल। आम्, एकक्षणम्। अतएव एतदं पश्यन्तु, एषः चतुरः अस्ति। सुरेषु ज्येष्ठः, षष्ठ्यन्तपरतया विग्रहं न कृतवान्। ओके, अस्तु अस्तु, समीचीनम्। इदानीम् सत्यं, षष्ठीसमासः न भवति। अत्र किञ्चित् वदामि, सैद्धान्तिकं वदामि। प्रकृते न निर्धारणे इति निषेधः तु निर्धारणषष्ठ्याः एव उक्तः। सत्यं, सप्तमी विभक्ति सा च निर्धारणषष्ठी केन उच्यते? यतश्च निर्धारणम् इत्यनेन। परन्तु निर्धारणे सप्तमी अपि उच्यते। निर्धारणसप्तम्याः निषेधः नास्ति, निर्धारणषष्ठ्यास्तु निषेधः अस्ति। अतएव सुरेषु श्रेष्ठः ज्येष्ठः इत्युच्यते। अपि च वस्तुतः षष्ठ्यन्तपरतया अपि अत्र समासः सम्भवति। तत् कथम् इति चेत्, यदि सुराणां ज्येष्ठः एवं षष्ठ्यन्ततया विग्रहं कृत्वा समासः वक्तव्यः, तर्हि अत्र निर्धारणषष्ठी न स्वीकरणीया, सम्बन्धषष्ठी स्वीकरणीया। सम्बन्धेनापि निर्धारणस्य निर्वाहः भवति। एषः सिद्धान्तः कारकप्रकरणे आलोच्यते। कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव। सम्बन्धषष्ठी तु बहु डेञ्जरस् षष्ठी अस्ति। नाम सुराः ये वर्तन्ते तेषु ज्येष्ठः यः वर्तते, तस्य ज्येष्ठस्य सुरैः सह ज्येष्ठत्वधर्मं पुरस्कृत्य कश्चन सम्बन्धः वर्तते। अतः तादृशसम्बन्धं पुरस्कृत्य यदि सम्बन्धषष्ठी उच्यमाना अस्ति तर्हि समासनिर्वाहः सम्भवति। यदि तु अत्र निर्धारणषष्ठी एव अस्ति तर्हि समासः सुतरां न भवति, तदा तु पृथक् प्रयोगः एव भवति। अतः उपायद्वयम्, अत्र निर्धारणसप्तमीं स्वीकृत्य विग्रहे निर्धारणसप्तमीं स्वीकृत्य समासः निर्वाह्यः, अथवा सम्बन्धषष्ठीं पुरस्कृत्य समासः निर्वाह्यः। एवमस्ति। अस्तु, उत्तममस्ति महोदय, धन्यवादः, अवगतम्। अन्यः कोऽपि प्रश्नः मान्यः? महोदय, अण्ड इति अस्ति खलु। आम्।
अण्डा इति अर्थे वा अथवा पात्रम् इत्यर्थे वा? आं पश्यन्तु, वस्तुतः अण्डं नाम अस्य तदेव। ब्रह्माण्डः इत्युक्ते अण्डा शेपल्ली भवति। आमामामां अ- तस्मिन् भवति, परन्तु तदेव अत्र लौकिकम् अण्डं नास्ति एतत्। यथा लौकिकम्। यथा कस्मिंश्चित् कालविशेषे महिलायाः गर्भे अण्डोत्पत्तिः जायते, पुरुषशुक्रेण पुनः अग्रे गर्भनिर्माणं जायते, अथवा कुक्कुट्यां मकरादिषु पक्षिषु यथा लौकिकानि अण्डानि जायन्ते, न तथा न तथा। अत्र तदेव नाम ईश्वरस्य तेजो विशेषः अत्र अण्डत्वेन विवक्षितः वर्तते। तत्र ब्रह्मणः उत्पत्तिः जाता, अतः सः हिरण्यगर्भः। एवं रीत्या अत्र समन्वयनं करणीयं भवति। हिरण्यगर्भात् जातः इति वा? हा, तत्र उक्तं खलु, पश्यन्तु, हिरण्यं हिरण्मयम् अण्डम्, एवं कुत्र उक्तमासीत्? हा, पितृविमातामपितामहः, हा, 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 हिरण्यं हिरण्मयम् अण्डं यत् अस्ति तस्य गर्भः इव। इदम् अण्डम् अस्ति खलु, अण्डस्य अन्तः कश्चन गर्भः भवति खलु, यथा कुक्कुट्याः अण्डं पश्यन्तु, तस्य अन्तः गर्भः कः अस्ति? जायमानः कश्चन प्राणिविशेषः, सावयवः कश्चन प्राणिविशेषः गर्भः इत्युच्यते। अण्डाकृतिः तु बहिर्भागात् तस्य नाम रक्षणाय भवति। अतः प्रकृते अण्डम् अस्ति हिरण्मयं, नाम तस्य विष्णोः तेजो विशेषः। तस्मिन् तेजो विशेषे अथवा तस्मिन् अण्डरूपी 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 यः तेजो विशेषः वर्तते, तस्मिन् एषः गर्भरूपेण स्थितः वर्तते। कः? ब्रह्मा। अस्तु। अतः हिरण्यगर्भः। अथवा अथवापि उक्तं तद्वा गर्भे अस्य, नाम तद् किं, तद् हिरण्मयम् अण्डम् अस्य गर्भे वर्तते, नाम हिरण्मय ईश्वरस्य तेजस्वरूपम् अस्य गर्भे वर्तते। यथा एवमपि व्युत्पत्तिः सम्भवति, यथा अन्तर्गर्भः भवति, मातॄणाम् अथवा कस्यापि प्राणिनः अन्तः गर्भः भवति, तस्मिन् गर्भे काचित् चेतना भवति, सा चेतना एव हिरण्यम् अथवा हिरण्मयम् इति भवति। अतः एवं रीत्यापि अत्र व्युत्पत्तिप्रकारः सङ्गतिं भजते। अतः विकल्पेन नाम प्रकारान्तरेणापि व्युत्पत्तिः उक्ता। एवं खलु? महोदय, एक अन्य प्रश्न अस्ति महोदय। अन्तर्भाविन्यर्थः हा, हा। महोदय शिष्ट प्रयोगम् अनुसृत्य एव लभते। शिष्टप्रयोगः अपि सत्यम्, अपि च प्रसङ्गानुरोधेन। यथा तत्र व्याकरणे एकः प्रयोगः उच्यते, शर्धञ्जहाः माषाः। तर्हि यदि तु तत्र णिच् स्यात् तर्हि शर्धञ्जहाः इति न स्यात्, शर्धञ्जाः इति किमपि स्यात्। अतः तत्र नाम शर्ध तत्र शर्धः भवति अपानवायुः। कुछ भी खा लेते हैं, गैस्ट्रिक हो जाती है, राजमाश खा लिया, यह खा लिया, उल्टा सीधा खा लिया, तो फिर अपान वायु छोड़ते हैं। एते माषाः तादृशाः भवन्ति, शर्धं त्याजयन्ति, नाम शर्धस्य त्यागं कारयन्ति, तत्र णिजर्थः अस्ति, तथापि णिच् न प्रयुज्यते। णिचं विना एव तत्र आयुर्वेदिकः कश्चन प्रयोगः अस्ति एषः, णिचं विना एव तत्र ण्यर्थः अन्तर्भाव्यते। अतः शिष्टप्रयोगाः एते भवन्ति। पुनश्च प्रसङ्गः यत्र यत्र भवति, काव्ये वा आयुर्वेदे वा वेदे वा, तत्र कथञ्चिदपि णिजर्थं विना सङ्गतिः कर्तुमेव न शक्यते, सङ्गतिं वयं कर्तुमेव न शक्नुमः। अतः तत्र अन्ततः णिजर्थः एव स्वीकरणीयः भवति, परन्तु णिच् तु न दृश्यते। अतः तत्र उच्यते अत्र धातोः अन्तः एव णिजर्थः स्थितः वर्तते, नाम अन्तर्भावितण्यर्थः एषः वर्तते।
व्याकरणे एषः विशिष्टः अपि च सूक्ष्मतया चर्च्यते विचारः बहुत्र प्रकरणेषु, कौमुद्यादिषु, काशिकादिषु, भाष्यादिषु। सामान्यतया अधुना भवताम् अस्य स्मरणं श्रवणं जातं चेत् व्याकरणे क्वचित् भवन्तः श्रोष्यन्ति यदि, तर्हि इतोपि स्पष्टता भविष्यति। अस्तु अतः भगिनि। बृंहति इति रूपं, परन्तु अर्थः तु बृंहयति इति आम्, एव। बृंहयति एतस्य अर्थः वर्तते। गजः अपि ब्रह्मणं करोति खलु? गजः कस्य ब्रह्मणं? वृद्धिं। ब्रह्मणं नाम वृद्धिः। न, गजस्य सौण्ड् ब्रह्मणम् इति न उच्यते खलु? इति उच्यते वा? हा, तर्हि आ, द्रष्टव्यं। सः शब्दः मम उपस्थितः नास्ति। तत्र बृंहणम् इति वा ल्युडन्तः प्रयोगः स्यात् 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 महोदय। द्रष्टव्य, अहं तं विषयं सद्यः न जानामि। गजप्रसङ्गः अपि धातुना सह अस्ति वा इति द्रष्टव्यम्। तर्हि अन्यः कोऽपि प्रश्नः? तर्हि मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्य नघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशस्य प्रथमकाण्डस्य प्रथमवर्गस्य अस्माकं क्रमे 15 एषः पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे ब्रह्मणः अवशिष्टानि नामानि आदाय पुनः उपस्थिताः भविष्यामः। तावता 16 खलु? 16 वा? एकक्षणं। 15 चतुर् नैव 15 एव। 15 15 एव 15 पाठः सम्पन्नताङ्गतः। अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।